प्रेहि प्रप्रेहि प्रथमः प्रथम इहि प्रप्रेहि प्रथमः इहि प्रथमः प्रथम इहि प्रथमो देवयतां देवयतां प्रथम इहि प्रथमो देवयतां प्रथमो देवयतां देवयतां प्रथमः प्रथमो देवयतां चक्षुश्चक्षुर्देवयतां प्रथमः प्रथमो देवयतां चक्षुः देवयतां चक्षुश्चक्षुर्देवयतां देवयतां चक्षुर्देवानां देवानां चक्षुर्देवयतां देवयतां चक्षुर्देवानां देवयतामिति देवयतां चक्षुर्देवानां देवानां चक्षुश्चक्षुर्देवानामुतो देवानां चक्षुश्चक्षुर्देवानामुतो देवानामुतो देवानां देवानामुतमर्त्यानां मर्त्यानामुत देवानां देवानामुतमर्त्यानाम् उतमर्त्यानां मर्त्यानामुतो मर्त्यानाम् मर्त्यानामिति मर्त्यानाम् यक्षमाणा भृगुभिर्भृगुभिर्यक्षमाणा यक्षमाणा भृगुभिः सजोखाः सजोखा भृगुभिर्यक्षमाणा यक्षमाणा भृगुभिः सजोखाः भृगुभिः सजोखाः सजोखा भृगुभिर्भृगुभिः सजोखाः स्वाहा स्वाहा सजोखा भृगुभिर्भृगुभिः सजोखाः स्वाहा भृगुभिरिति भृगुभिः सजोखाः स्वाहा स्वाहा सजोखाः सजोखाः स्वर्जन्तु जन्तु स्वाहा सजोखाः सजोखाः स्वर्जन्तु सजोखा इति सजोखाः स्वर्जन्तु जन्तु स्वाहा स्वर्जन्तु जजमाना जजमाना जन्तु स्वाहा स्वर्जन्तु जजमानाः जन्तु जजमाना जजमाना जन्तु जन्तु जजमानाः स्वस्ति स्वस्ति जजमाना